हमने कक्षा 8 आत्मश्रद्धा प्रभाव, कक्षा 8 संस्कृत विषय, इसमें आत्मश्रद्धा प्रभाव, इसके अंदर स्वाध्याय के प्रश्न के उत्तर दिख रहे हैं। तो दोस्तों, मैं अभी पढ़ रहा हूँ, आप ध्यान से सुने। एक बालक आसीत्, तस्य नाम एकलव्य आसीत्। सः धनुर्विद्या पठितुम् इच्छति स्म। एकदा सः द्रोणाचार्यस्य समीपम् अगच्छत्। अवदत् च, गुरुदेव, अहम् अपि धनुर्धर भवितुम् इच्छामि, कृपया मां स्वीकुरु। आचार्य प्रत्यवदत्, अहं कौरवान् पाण्डवान् च पाठयामि। अहं भवतः शिष्यरूपेण स्वीकार कर्तुं न शक्नोमि। परंतु आचार्य प्रति तस्य श्रद्धा शिथिला न अभवत्। स आचार्यस्य द्रोणस्य एकां मूर्ति अर्चयत्। स प्रतिदिनं मूर्तिम् अनमत। प्रातः आरम्भ सायंकालपर्यन्तं धनुर्विद्या अभ्यासम् अकरोत्। शनैः शनैः स कुशल धनुर्धर अभवत्। एकदा तस्मिन् वने गुरुद्रोण पाण्डवे कौरवे च स आगच्छत्। एक कुर्कुर तान् दृष्ट्वा अभवत्। अर्जुन धनुष्यम् उत्थापयति स्म। तदेव एकलव्य बाणे तस्य कुर्कुरस्य मुखम् असीवेत। द्रोणाचार्य एतत् दृष्ट्वा तत्र आगच्छत्। तं च अपृच्छत्, कं तव आचार्य? तदा स द्रोणाचार्य तां मूर्तिम् अदर्शयत्। एकलव्य गुरुश्रद्धाया स्वयं श्रद्धाया च प्रतीकः अस्ति। एकलव्य अस्मान् शिक्षयति, स्वयं ज्योति स्वयं प्रज्ञा भवतु। यदि अस्मासु आत्मश्रद्धा अस्ति तर्हि कोऽपि सिद्धि दुर्लभा नास्ति। अनन्तरम् आत्मश्रद्धाया बलेन स श्रेष्ठ धनुर्धर अभवत्। यानी કહેવાનું અહીંયા શું છે કે તુમ શબ્દનો જે પ્રયોગ છે એ ભવિતુમ, ખાદિતુમ, ચલિતુમ, પઠિતુમ, એ શબ્દનો પ્રયોગ આપણે ત્યાં આપણા આ પાઠમાં થયો છે અને એને આધારે આપણે અત્યારે શું કરવાની છે? ખાલી જગ્યા પૂરવાની છે। તો ઉદાહરણમાં દર્શાવ્યા પ્રમાણે કૌંસમાં આપેલા ધાતુના રૂપો બનાવી ખાલી જગ્યા લખો। उदाहरण में दिखाए हुए कौंस के अधीन धातु के रूप बना के खाली जगह पूर्ति कीजिए। स धनुर्विद्या पठितुम, पठ पठितुम, भव भवितुम, खाद खादितुम, चल चलितुम। स धनुर्विद्या पठितुम इच्छति, पठ पठितुम। स अध्यापक खाली जगह इच्छति, भव भवितुम, स अध्यापकम भवितुम इच्छति। अहम रोटिका खाद खादितुम इच्छामि। भवान उद्याने चल चलितुम इच्छति वा। तो यहाँ तुम का प्रयोग किया गया है। प्रश्न नंबर 7 में आपको धनुष्य का चित्र ड्रॉ करना है, बनाना है। और लास्ट में जो वाहनम दिया है शकटम गाड़ू, शकटम गाड़ू, वायुयानम हवाई जहाज,
वायुयानम हवाई जहाज विमान, द्विचक्रिका साइकिल, द्विचक्रिका साइकिल, जलयानम वहाण, जलयानम वहाण। तो दोस्तों मित्रों, यहाँ पाठ 3 आत्मश्रद्धाय प्रभाव कक्षा 8 ધોરણ 8 સંસ્કૃતમાં પૂરો થાય છે। તો હવે આપણે આપણી આઈડિયલ સ્વાધ્યાય પોથીમાં મળીશું। ત્યાં સુધી અતુલ યાજ્ઞિકને રજા આપશો। શુભ દિવસ જાય એવી શુભેચ્છા। થેન્ક યુ।